तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्य समारम्भात् मय्यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मय्यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्य समारम्भात् मय्यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्य समारम्भात् मय्यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्य समारम्भात् मय्यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्य समारम्भात् मय्यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्य समारम्भात् त्वमस्मिन् कार्यनिर्योगे हनुमन्यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्य समारम्भात् मय्यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्य समारम्भात् मय्यत्नपरो भवेत्।